अभी हम जा रहे हैं, कहाँ जा रहे हैं? गाँव। गांव जा रहे हैं। गाँव के आज पहले आने के बाद जीराम जाएंगे। हाँ, अभी हम गांव जा रहे हैं। ये है फतेहगढ़ जंगल। क्या? फतेहगढ़ जंगल। फतेहगढ़ जंगल। हाँ, ये जंगल अभी हम क्रॉस कर रहे हैं। दोनों तरफ देखो जंगल। जंगल में एक तो गुफा है। हाँ। एक तो टाइगर है। ପହଞ୍ଚି ଏଠି ଓହ୍ଲେଇ ଆମେ ଆସିଲୁ, ଆମ ଘରେ ପହଞ୍ଚିଗଲୁ। ଗାଁ ଘର ଇଏ ଆମର। ହଁ, ଗାଁ ଘରେ ପହଞ୍ଚି ଆମେ ଘରକୁ ଆସିଲୁ। ଘରେ ଏଠି ସମସ୍ତେ ଚପଲ ହେକା ରଖି ଘର ଭିତରେ ପ୍ରବେଶ କଲୁ। ଇଏ ହେଉଛି ଆମର ଘର। ଗାଁରେ କେବଳ ଆମର ବୋଉ ରହୁଛି ତ ଟିକେ ଅସଜଡ଼ା ଅଛି ଘର। ବାପା ଆମର ଚାଲି ଯାଇଛନ୍ତି। ଆସନ୍ତାକାଲି ହେଉଛି ତାଙ୍କର ଶ୍ରାଦ୍ଧ। ସକାଳୁ ଉଠି ଘର ସଫା କରି, ଘର ଦ୍ୱାର ସବୁ ଓଳା ପୋଛା କରି, ତ ବାହାର ସଫା କରି, ତ ବାହାର ଦାଣ୍ଡ ଦୁଆର ସବୁ ଧୁଆଧୁଇ ହେଇଛି। ହେଲା, ଧୁଆଧୁଇ ସରିଛି। ଏ ଜାଗା ପରିଷ୍କାର ପରିଚ୍ଛନ୍ନ ହେଇଯାଇଛି। ଇଏ ଆମର ଘର ଦୁଆର। ମୋ ଝିଅ ଉଠି ଯାଇଛି। ଦେଖି ଝିଅ, ଝିଅ, ନିଦ ଭାଙ୍ଗିଗଲା? ଆରେ ରେ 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 ରେ, ଗୁଡ୍ ମର୍ଣ୍ଣିଂ। ତାପରେ ଏପଟେ ଆସିଗଲେ। ବର୍ତ୍ତମାନ କାଠ ବୁହା ଚାଲିଛି ରୋଷେଇବାସ ପାଇଁ। ଆମ ଖୁଡ଼ି ଆଉ ମାମିନି, ଇଏ ହେଉଛି ମୋର ମୋଟି ଭଉଣୀ ମାମିନି, ଖୁଡ଼ି ସବୁ ପରିବା ପତ୍ର କାଟୁଛନ୍ତି। ହେଲା, ଆଜି ଭୋଜି ହେବ। ଇଏ ହେଉଛନ୍ତି ମୋ ବାପା, ଯିଏକି 2020 ମସିହା 7 ସେପ୍ଟେମ୍ବର, ଆଶ୍ୱିନ ମାସ କୃଷ୍ଣ ପକ୍ଷ ପଞ୍ଚମୀ ତିଥି, ରାତ୍ର 8 ଘଣ୍ଟିକା 30 ମିନିଟ୍ରେ ଚାଲି ଯାଇଥିଲେ। ସେତେବେଳକୁ ତାଙ୍କ ବୟସ ହେଇଥିଲା 70 ବର୍ଷ। ଆଜି ହେଉଛି ସେଇ ଦିନ, ସେଇ ମାସ ଆଉ ସେଇ ତିଥି, ଖାଲି ତାରିଖ ଅଲଗା। 22 2024, 22 ସେପ୍ଟେମ୍ବର 2024। ଆପଣଙ୍କର? हाँ, नमस्ते करो आप। नमस्ते। नमस्ते दादाजी। नमस्ते दादाजी। ଏପଟେ ପରିବା କଟା ସରିଗଲା। ଟମାଟୋ ଖଟା ପାଇଁ ଟମାଟୋ କଟା ସରିଯାଇଛି। ଇଏ ଘାଣ୍ଟ ପାଇଁ ପରିବା କଟା ସରିଛି। ଏଠି ମାମିନି ସାହୁ ନଡ଼ିଆ କୋରି ଲାଗିଛନ୍ତି। ଆହୁରି ନଡ଼ିଆ ଅଛି, କୋରାଯିବ ପିଠା ପାଇଁ। ଯେତିକି ତ ଦେଖେଇ ଦିଅ। ଖୁଡ଼ି, ଏଇଟା କ'ଣ ବସେଇଛ? କ୍ଷୀରି। କ୍ଷୀରି ବସିଛି, କ୍ଷୀରି। କ୍ଷୀରି ବସିଛି। ଇଏ ଆମ ବଡ଼ ଖୁଡ଼ି। ଆଉ ଏପଟେ କ'ଣ ବସେଇଛ? ଡାଲି। ଡାଲି। ଆଉ ଏପଟେ ଜୁଲି। ୟୁଟ୍ୟୁବରେ ଛାଡ଼ି। ଇଏ ଡାଲି ପରେ ବସିଛି ଜୁଲି। ଇଏ କରୁଛି କ୍ଷୀର। କ'ଣ ଏଇଟା କରୁଛୁ ଲୋ? କାଟୁଛୁ ବା। କ୍ଷୀର କାଟିକି, ଆଚ୍ଛା, କ୍ଷୀରିରେ ପଡ଼ିବ। ହଉ ଲୋ, ହଉ। ସେ ୟୁଟ୍ୟୁବରେ ଛାଡ଼ି। କାଜୁ। ଏଇଟା ପିଣ୍ଡ ଦେବା ପାଇଁ ସବୁ ଜିନିଷ ରେଡ଼ି ହେଇଛି। କ'ଣ? ଜିରା, ଲୁଣ, ଜାଇ, ଚାଉଳ, ସାରୁ, କଖାରୁ, କଦଳୀ, ଗୁଆ ଆଉ କ'ଣ ସୂତା, ସବୁ ଜିନିଷ ଇଏ ରେଡ଼ି ହେଇଛି। ତାପରେ ଇଏ କ'ଣ? ପିଣ୍ଡ। କ'ଣ ନଡ଼ିଆ, ଚାଉଳ, ରାଶି, ଘିଅ କ'ଣ ସବୁ ପଡ଼ିକି, ମହୁ ସବୁ ପଡ଼ିକି ଏଇଟା କ'ଣ ରେଡ଼ି ହେଇଅଛି। ତାପରେ ଇଏ ଦୀପ, ବାକି କଦଳୀ ପତ୍ର। ତାପରେ ଏପଟେ ବ୍ରାହ୍ମଣଙ୍କୁ ଛଞ୍ଚା ଦେବା ପାଇଁ ଦକ୍ଷିଣା, ଚାଉଳ, ପରିବା ସବୁ ରେଡ଼ି କରାଯାଇଛି। पैर छू के नमस्ते करो। नहीं, पैर छू के, पैर छू के नमस्ते करो।। पैर छू, पैर छू के नमस्ते करो। ओहो, તમે ક્યાં ઓલેલો କହିଲ? मामा पर छुके ये तो पैर छू के नमस्ते करो। नमस्ते। नमस्ते। रुक जाओ, पैर छू के नमस्ते करो। नमस्ते। ଆମେ ତମକୁ କେତେ ଖୋଜୁଛୁ, ଭଲ ପାଉଛୁ, ତମେ କଣ ପଳଉଛ ହେଲେ? हाँ वृंदा। बाबा बाबा। पैर छू के नमस्ते करो। ଏ ଫଟୋ ଏଇ ଯୋଉ ଚୌକି କରି ଥୁଆ ହେଇଛି, ନେଇ ଗାମୁଛାଟା ତାକୁ ଦେଲି, ଲୁଗା ଗାମୁଛା ଆଣିକି ଦେଲି, ସବୁ ପିନ୍ଧିଲେ ପଳ। परमात्मा चौबटुस्वरभात्मने नमः। लाभस्तेषां जयस्तेषां सुततेषां पराजयाः तेषामिन्दिवरोष्याम हृदयस्तु जनार्दनं वतसि कुसुमश्यामं पद्माख्यं पीतवाससं कदम्बमालिन कृष्णो ध्यायतां नास्ति दुर्गति। श्रीं क्लीं क्लीं बटुकाय नमः। ॐ नमो विष्णु हर विष्णु हर विष्णु। ॐ नमो विष्णु हर विष्णु हर विष्णु। गङ्गेश्च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधि कुरु कुरुक्षेत्रे या गङ्गा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि अद्य साम्वत्सर श्राद्ध कर्म संकल्प काले भवन्त्यः विष्णुः गङ्गाद्या सरितो अत्रागच्छत। ॐ नमो विष्णु हर विष्णु हर विष्णु। शुक्लाम्बरधर विष्णु शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नोपशान्तये स्फूर्ति सकलकल्याणं भाजनं जायते पुरुषोत्तमज नित्यो भजामि शरण हरे। शङ्ख चक्र गदापाण द्वारका निलयाच्युत गोविन्दं पुण्डरीकाख्यो रक्षां शरणागतः। ॐ नमो विष्णु हर विष्णु हर विष्णु। अद्य यः पुण्यनि विशिष्टे भूप्रदेशे मासानुमासे आषण्डमासे शुभे कृष्णे पक्षे अद्य यः पञ्चमान्दन्तितो अद्य यः आदित्यवासरे द्विजानामधेय नक्षत्रे कन्या भास्कर मेषराशि चन्द्रमसि स्थानवस्थितेषु भौमादि ग्रह योग लग्न करण कोटकांशकेषु एवं विधि विशिष्टायां पुण्यायां पुण्यतीर्थौ नागोसु गोत्र श्रीमान् हरिदासनं तस्य पितृपितामह पितामहानां रजकिशोरदासानं तस्य पितामह तस्य पितामह विश्वचन्द्रदासनं तस्य प्रपितामहानं वैष्णवदासनं साम्बुज स्नातक कर्म संकल्पमहं कुर्वीयः। अस्मन् संकल्पिते कर्मणि सिद्धिरस्तु जावन्तु मया शिव संकल्पमस्तु। शुभं भवतु, शुभं भवतु, शुभानि भवतु। यज्वागत दूरमुदेति दैवं ददुसुत तथैव इति दुरगमं ज्योतिषा ज्योतिरेकं तन्ने मना शिव संकल्पमस्तु। संकल्पित कर्मणि सिद्धिरस्तु। ॐ स्वागतं सुस्वागतं मया श्राद्धकर्मि मन्त्रात्मन्मन्त्राकृतनुपरितं ब्रह्मवादने भवितव्य भविष्य मया श्राद्धकर्मणे सम्पादन सम्पाद सम्पादमस्तु। कालसङ्ग विश्वे देवा कामसङ्ग विश्वे देवा वायस्या वायो आवाहन संस्थापन सन्निधान सन्निरोधन सबलीकरण अभिमुण्डन ध्यान मुद्रा मूर्तिकरण महामुद्रा परिकरणानि दश। कालसङ्ग विश्वे देवा कामसङ्ग विश्वे देवानां नमः आसनं नमः। कालसङ्ग विश्वे देवा कामसङ्ग विश्वे देवा पादासनं नमः। कालसङ्ग विश्वे देवा कामसङ्ग विश्वे देवा अर्घं नमः। गन्धद्वारां दुराधर्संनिष्ठपूतां गणेशे ईश्वरी सर्वभूतानां त्वां यो एतं। कालसङ्ग विश्वे देवा कामसङ्ग विश्वे देवा गन्धर्व नमः। सक्षते रक्षितपत्न्याः बहुरात्रे पश्विनक्षत्राणि कुमुसन्नवातं निशानं मयिशानं सर्वलोकमयिशानं नमः। वनस्पतिरसदभूतो गन्धाढ्यो सुमनोहर आग्रेयं सर्वदेवानां धूपयो प्रतिगृहेदं। कालसङ्गो विश्वे देवा कामसङ्गो विश्वे देवा धूपसुधां नमः। सुप्रकाशो महादीपो सर्वत्रोतिमीरापः सर्वाभ्यन्तरो ज्योतिर्दीपयो प्रतिगृहेदं। कालसङ्गो विश्वे देवा कामसङ्गो विश्वे देवानां दीपः स्वाहा। धूपदीपान्ते आचमनीयं सदा विख्यं पुत्रं चैव तारणं चापगुण्डनं धनमुद्रा मूर्तिकृतो महामुद्रा पूजा सर्वसंस्कृति। कालसङ्गो विश्वे देवा कामसङ्गो विश्वे देवा अतिथि अभ्यागतेभ्यो नमः। तथा विभागमृतनैवेद्यं स्वाहा। नैवेद्यन्ते आचमनीयं सदा प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदनाय संसमानाय स्वाहा। गन्धे प्रदेयाचमनीयं सदा नागपुत्रस्य अस्मि यजमानस्य पितृ रजकिशोरदासानङ्गावैश्येयावाय नागोसगोत्रस्य तस्य पितामह कृष्णचन्द्रदासानङ्गावैश्येयावाय नागोसगोत्रस्य प्रपितामहानं वैष्णवदासानङ्गावैश्येयावाय पितृपितामह प्रपितामहानं एषं आसनं नमः। पितृपितामह प्रपितामहानं आसनं नमः। पादासनं नमः तस्य पितृव्रजकिशोरदासानां नमः अर्घ्यं सुधां नमः पितामहविश्वचन्द्रदासानाम् अर्घ्यं सुधां नमः प्रपितामहन् वैष्णवदासानां केशवर्घ्यं सुधां नमः अन्धद्वारं दुराधसं दिष्टभूतां गरेशिणे ईश्वरेश्वरभूतानां त्वां यो कोवैत्रं व्रजकिशोरदासानां पुत्रपर्यन्ते गन्धपुष्पं तुभ्यं सुधां नमः तस्य पितामह कृष्णचन्द्रदासानां पुत्रपर्यन्ते गन्धपुष्पं तुभ्यं सुधां नमः शुद्धकवितामहानां वैष्णवदासानां गन्धपुष्पं तुभ्यं सुधां नमः वनस्पतिरसदभूतो आगधूप वनस्पतिरसदभूतो गन्धाढ्यो सुमनोहरवाग्धैर्लोकानां धूपयोक्तेजो यदां तस्य पितृपिता पितामहानां नमः व्रजकिशोरदासानां धूपदीपं सुधां नमः पितामहानां कृष्णचन्द्रदासानां धूपदीपं सुधां नमः पितामहानां वैष्णवदासानां एष धूपो एष दीप स्वधा नमः कान्ते आचमनीयं स्वधा सुमन्दा लोकानां पितृसदनमसि पितृस्वस्थानमसि। ବଡ଼ କୁକୁର ମିଳୁନି ନା। ହଁ। ओम कालसंग विश्वे देवा कामसंग विश्वे देवानां नो बाधे पाते। ओम कालसंग विश्वे देवा कामसंग विश्वे देवाय समुन्नादिकं तुभ्यं सुधां नमः नागसुपुत्रस्य अस्मि यजमानस्य पितृ व्रजकिशोरदासानां यसमुन्नादिकं जिष्मभ्यतुभ्यं सुधां नमः नागसुपुत्रस्य तस्य पितामह कृष्णचन्द्रदासानां यसमुन्नादिकं जिष्मभ्यतुभ्यं सुधां नमः नागसुपुत्रस्य प्रपितामहानां वैष्णवदासानां यसमुन्नादिकं जिष्मभ्यतुभ्यं सुधां नमः नैवेद्यन्ते नमः आचमनीयं स्वधा ओम प्राणाय पनाय व्यानाय समानाय स्वाहा कुं प्रतियाचमनीयं स्वधा ओम आपहिष्टामयर्भूभो स्थानौजो हेरुणाय चक्षसे योगशिवतमरस तस्य भाजयते हनौस तिरिव मातर तस्माङ्गराङ्गमावो यो आपुगयाय जिन्मद आपो जन यथाचन ଗୋଟେ ବେଲାଟା ଧରିକି ଆ। क्रिया जेता च कुटचूडा च यतरह विनयश्रोता च सम्नाहं न क्रियन्ते योगिनी तथा तथा परे भौम धोतेन नानेन जान्तु तथा पराङ्गति विकीर्ण पिण्डं तुभ्यं उदान्नम बाण बाण नागसोगोत्रस्य अस्मिन् यजमानस्य पितृपिता प्रपितामहानां नमः। व्रजकिशोरदासानां एष पिण्डं तुभ्यं सुधां नमः नागसोगोत्रस्य तस्य पितामहानां नमः कृष्णचन्द्रदासानां एष पिण्डं तुभ्यं सुधां नमः नागसुगोत्रस्य तस्य प्रपितामहानां वैष्णवदासानां नमः एष पिण्डं तुभ्यं सुधां नमः। ओम परिधासे यशोधासे पान्न कहीं ओम परिधासे यशोधासे दीर्घायित्वाय ततम जीवानुरचाय ପାନ ନ ଖାଉ। ପାନ କହିଲନି? ପାନ କହିଲନି, ଗୋଟା ପାନ ଆଣିଥାନ୍ତ। पितामहानां नमः कृष्णचन्द्रदासानां नमः पिण्डोपरि गन्धपुष्पं तुभ्यं सुधां नमः प्रपितामहानं वैष्णवदासनं पिण्डोपरि गन्धपुष्पं तुभ्यं सुधां नमः धूप वनस्पतिरसदभूतवन्नाट्यो सुमनोहरवाग्रेयं वापितुलोकानं धूपतुभ्यं सुधां नमः कृष्णचन्द्रदासनं धूपतुभ्यं सुधां नमः कृष्णदासनं धूपतुभ्यं सुधां नमः दुबन्ते आचमनीयं स्वधासु प्रकाशो महादीपो सर्वत्र तिमिरापहसाभ्यन्तरो ज्योते दीपो प्रतिगृहे भजकुशदासानां एष दीपो तुभ्यं सुधां नमः कुशदासानां एष दीपो तुभ्यं सुधां नमः वैष्णवदासानां एष दीपो तुभ्यं सुधां दीपन्ते आचमनीयं तुभ्यं सुधाः। ପିତୃପିତାମହ ପିତାମହାନାଂ ନମଃ ମୁଖବାସଂ ତୁଭ୍ୟଂ ସଦାଃ। ଧୂପଦାନୀ ନଡ଼ିଆ କଥା ଟିକେ ଆଉ ଧୂପଟା। ପୁଷ୍ପଚନ୍ଦ୍ରଦାସନାं ମୁଖବାସାର୍ଥେ ପିଣ୍ଡୋପରି ତାମ୍ବୂलं ତୁଭ୍ୟଂ ସୁଦାନ ପ୍ରপিତାମହାନାଂ ବୈଷ୍ଣବଦାସନା ପିଣ୍ଡୋପରି ମୁଖବାସାର୍ଥେ ତାମ୍ବୂलं ତୁଭ୍ୟଂ ସୁଦାନମ ତାମ୍ବୂଳାନ୍ତେ ଆଚମନୀୟଂ ସଦା ପ୍ରପିତାମହାନାଂ ଆଚମନୀୟଂ ସଦା ବୁଧ ପ୍ରପିତାମହାନାଂ ଆଚମନୀୟଂ ସଦା ନମଃ। ଏମିତି ଲମ୍ବେଇକି ଜଳଧାର ପଞ୍ଚମ ଭବତେ କଲା ପିଣ୍ଡ ଉପରେ ପିଣ୍ଡ ଉପରେ ପିଣ୍ଡ ଉପରେ ପିଣ୍ଡ ଉପରି ଜଳଧାରಂ ଦଦ୍ୟାତ। ଉର୍ଜୁಂ ଭବତେ କଲାଳ ପିଣ୍ଡ ଉପରି ଜଳଧାରಂ ଦଦ୍ୟାତ। ଉର୍ଜୁಂ ଭବତେ କଲାଳ ପିଣ୍ଡ ଉପରି ଜଳଧାରಂ ଦଦ୍ୟାତ। ନମସ୍କାର। ପିତା ଧର୍ମ ପିତା ସ୍ୱର୍ଗ ପିତା ହି ପରମ ତପ ପିତରି ମାପନ୍ୟପ୍ୟନ୍ତେ ସର୍ବଦେବତାଃ। ତ୍ୱମେବ ମାତା ଚ ପିତା ତ୍ୱମେବ ତ୍ୱମେବ ବନ୍ଧୁ ଚ ସଖା ତ୍ୱମେବ ତ୍ୱମେବ ବିଦ୍ୟା ଦ୍ରବିଣं ତ୍ୱମେବ ତ୍ୱମେବ ସର୍ବଂ ମମ ଦେବ ଦେବ। କାୟେନ ବାଚା ମନସେନ୍ଦ୍ରିୟୈର୍ବା ବୁଦ୍ଧିମତବା ପ୍ରକୃତି ସ୍ୱଭାବା କରୋମି ଯଜ ସକଳ ପରସ୍ମୈ ନାରାୟଣୀ ବୈ ସମର୍ପୟାମି ନମଃ। ହଁ, ପୂର୍ବକୁ ନଗରି ତିନିଥର ଦବ। ହରି ଓಂ। ନମସ୍ତେ ସୂର୍ଯ୍ୟାୟ ସହସ୍ରଭାନବେ ନମସ୍ତେ ବୈଶ୍ୱାନର ଜାତବେଦସେ ତ୍ୱମେବ ଚାତ୍ମତେ ଦେବାୟ ନମସ୍ତେ ନମో ଭଗବତେ ତୁଭ୍ୟଂ ନମସ୍ତେ ଜାତବେଦସେ ରତମର୍ଗମୟା ଭାନସଂଗୃହାଣ ନମସ୍ତେ। ହେ ସୂର୍ଯ୍ୟ ସହସ୍ରାଂଶୁ ଅନୁକମ୍ପାୟ ମାं ଭଗବତ୍ୟା ଗୃହାଣ ଦିବାକର ଜବା କୁସୁମ ସକାଶಂ କଶ୍ୟପେୟଂ ମହାଦୁତି ଧୁନ୍ଦାରିସର ପାପ ବ୍ରହ୍ମ ତସ୍ମై ଦିବାକର। ପୁରୀ ଏଷ ଧୂପ ତୁଭ୍ୟଂ ସୁଧାନ ନମଃ। ତସ୍ୟ ପିତୃପିତାମହ ପ୍ରପିତା ପିତୃପିତାମହାନା ପିଣ୍ଡୋପରି ଧୂପ ତୁଭ୍ୟଂ ସୁଧାନ ନମଃ। ଧୂପାନ୍ତେ ନମଃ ଆଚମନୀୟଂ ସୁଧାନ ନମଃ। ପିତୃପିତାମହ ପ୍ରପିତା ପିତୃପିତାମହାନା ପିଣ୍ଡୋପରି। ଓಂ ଧର୍ମ ବସ ଧର୍ମୋ ଦଦାସି ଦୟା ପୁଣ୍ଣା ସନ୍ତୁ ପୁଣ୍ଣା ମନୋରଥା ଶତ୍ରୁଣା ବୁଦ୍ଧିନା ସନ୍ତୁ ମିତ୍ରଣା ବୁଧେସ୍ତବ ଅଭ୍ୟଦିନ ସନ୍ନେ ମନସା ପୁଣ୍ଣାର୍ଥନମା ଶତଦୀର୍ଘାୟତ ପ୍ରତିହତ ବଳ ବୀର୍ଯ୍ୟ ସମନ୍ବିତ। ଏ ବର୍ଷା ହେଲା। ମହାଲକ୍ଷ୍ମୀ ସ୍କନ୍ଧୁ ଲକ୍ଷ୍ମୀସ୍ତେ ପଙ୍କଜାକେ ଦିବସୋଦରେ ଭାରତୀ କଣ୍ଠ ଦେଶେ ବର୍ଦ୍ଧନ୍ତାଂ ବନ୍ଧୁବର୍ଗା ସବଳ ରିପୁଣା ଜନ୍ତୁ ପାତାଳ ମୂଳ ଦେଶେ ଦେଶେ କୀର୍ତ୍ତି ପ୍ରସଦ ଭବଦାନ କୁଳ ପୁଣ୍ୟಂ ରାମଜୀ ଗୌତମ ପୁତ୍ର ପୌତ୍ର। ଆମର କଣ ପାଇଁ ଶାଶୁ କହୁଥିଲା କି? ଯାଉନୁ। ସର୍ବଲୋକ ଆୟୁ ଦେହି ସୋ ଦେହି ଶ୍ରିୟಂ ଦେହି ତୁମର ପୁତ୍ର। ହଁ। ଆଶୀର୍ବାଦ କର କେମିତି ଭଲରେ ରହ। ବନ୍ଧୁ। ଆଜ୍ଞା ମାମା, ଆଜ୍ଞା। ବସିଛି ଆଉ। ପିଠା କରୁଛ? କୋଉ ପିଠା ଏଟା? କାକେରା ପିଠା। କାକେରା, ଆରିସା? କାକେରା। ଆରିସା ନାହିଁ? ଇଏ ମାମିନି ସାହୁ କରୁଛି। ଆଉ ଅ ମଞ୍ଜୁ ଭାଇ ଗୋଲିଆ କାହାର ହେଉଛି? ଲକ୍ଷ୍ମୀ ମାମି। ନା ଯା କରିବନି। ମୋ ଗୋଡ଼ ହାତ। ଘଟୋତ୍କଚ ତ ଆଉ। ବହୁତ କଥା କହୁଛୁ ଏଠି। ଏ ଡାକିଲା ଡାକିଲା, ଯା ଯା ଯା, ଖାଲି ଆଣିବୁ। ଆଣିଲେ ଯିବୁ। ଆଣେ ଆଣେ। ପୁରୋହିତ ସବୁ ପୂଜା କରିକି ଗଲା ପରେ ଇଏ ହେଉଛି ସବୁ ଘରର ରୋଷେଇ ସରିଲା ପରେ ଆମର ଯାହା ସବୁ ଭୋଗ ପାଇଁ ଯାହା ରୋଷେଇ ହେଇଥିଲା, କ୍ଷୀରି, ଅନ୍ନ, ଘାଣ୍ଟ, ଖଟା, ଡାଲି, ସେ ସବୁକୁ ପିତୃପୁରୁଷକୁ ଭୋଗ କରାଯାଉଛି। ଇଏ ଭୋଗ ହେଇସାରିଲା ପରେ ପୂଜା କରାହେଉଛି, ଯେଉଁଟାକି ଏଇଟା ପତ୍ର ଭୋଗ, ଯେଉଁଟାକି ଚଢ଼ାଯିବ। ଏଇଟା ହେଇସାରିଲା ପରେ ଇଏ ଯିବ ଈଶାଣରେ ପୂଜା ହେବା ପାଇଁ, ଈଶାଣରେ ଦେବା ପାଇଁ। ଦେନ୍ ଆମର ଅର୍ପଣ କରିବା ପାଇଁ ଯାହାଙ୍କ ଉଦ୍ଦେଶ୍ୟରେ ଶ୍ରାଦ୍ଧ ଦିଆଯାଉଥିଲା ତାଙ୍କୁ ଗୋଟେ ଦିଆଯିବ। ତାପରେ ବାକି ସମସ୍ତେ ଘରେ ପ୍ରସାଦ ହିସାବରେ ପାଇବେ ଏଇଟା। ହେଇସାରିଲା ପରେ ଏଇଟା ବର୍ତ୍ତମାନ ଆମର ଈଶାଣ ପାଖରେ ଆଉ ଥରେ ଈଶାଣକୁ ଅର୍ପଣ କରାଯାଉଛି ଘରର, ଯେଉଁଟାକି ପିତୃପୁରୁଷଙ୍କର ସବୁ ଏଇଠି ଅଛି। ବର୍ତ୍ତମାନ ଏଠି ଭୋଗ ଦିଆହେଉଛି ବାପାଙ୍କ ଉଦ୍ଦେଶ୍ୟରେ, ଯେଉଁଟାକି ତାଙ୍କ ପାଇଁ ଯେଉଁ ଶ୍ରାଦ୍ଧର ଆୟୋଜନ କରାହେଇଥିଲା ପୁରା ପୁରୋହିତ ସବୁ ପୂଜା କରି ଗଲା ପରେ, ଯେଉଁଟାକି ଆମର ଘରର କ୍ଷୀରି ଭୋଗ, କ୍ଷୀରି, ଖଟା, କ୍ଷୀରି, ପିଠା, ଅନ୍ନ, ଡାଲି, ଘାଣ୍ଟ ଯାହା ବି ଭୋଗ ହୋଇଥିଲା ତାଙ୍କୁ ବର୍ତ୍ତମାନ ଅର୍ପଣ କରାଯାଉଛି। ଆଉ ଏଇଟା ଅର୍ପଣ ସରିଲା ପରେ ଶ୍ରାଦ୍ଧର ସବୁ କାର୍ଯ୍ୟ ସରିଲା, ପୂଜାପୂଜି ଆଉ ଯାହାକୁ ଅର୍ପଣ କରିବା କଥା ସେ ସବୁ କାର୍ଯ୍ୟ ସରିଲା। ବର୍ତ୍ତମାନ ଆ ପରେ ହେଉଛି ଭୋଗ ଖାଇବା ପ୍ରୋସେସ୍। ଇଏ ସରିଲା ପରେ ପୂଜା କରାହେଲା, ଏଠି ପାଣି ଦିଆହେଉଛି, ମୁଣ୍ଡିଆ ମରା ହେଉଛି, ପୁରା ସମସ୍ତ କାର୍ଯ୍ୟ ପରେ ଆଜି ଏଇଠାରେ ଆମର ଶ୍ରାଦ୍ଧର ଯେତେ ସବୁ କାର୍ଯ୍ୟ ଥିଲା ସବୁ ଜିନିଷ ଏଇଠି ଆମର ବର୍ତ୍ତମାନ ଆଜି ପାଇଁ ସମାପ୍ତ ହେଉଛି। ଅନ୍ନ, ଡାଲି, ଖଟା, ଏଇଟା କ୍ଷୀରି, ପିଠା ଆଉ ଘାଣ୍ଟ ତରକାରୀ। ଭାଇ କୋଉଠି କହିଲା ଗୃପ? ଯାଉଛି। ସାଇ ଚାଲୁ, ହାତ ଚାଲୁ, ପ୍ରଶାନ୍ତ ଖା। ପ୍ରଶାନ୍ତ ରେଡ଼ି, ଆମର ଖାଇବା ସେ ରାଜ କରୁଛି।